मुद्रा अमृतकृत्य मुद्रा पुरवी करवाणि। ओम भर्गस्व ब्रह्मण सर्वोपचारात् आसनो नमः, पादासनो नमः, पाद्यं नमः, शिरसि अर्घमस्या उदे भक्तो नमः, पुष्पानुगोचर उपस्या दिवस्या धूपदीपं आसोन्यगुणसदा नानाविधमुदतुल्यं तुच्छगतरव्य नैवेद्यं प्राणादिपञ्चमुद्रापदवस्य पुष्पाञ्जलि गृहीत्वा हे ब्रह्मापदमसत्ता सर्वसिद्धतधति दक्षिणे चक्रमाला दासो कुसुरादिनवच सकल सुरगणै पूज्यमाना त्रिकालै गायत्री वेदमाता पूजित पदजुग सर्वदेव्या च पूज्या पदमासीनमदकीलं तव पदजुगलं चिन्तये सर्वदा। पंकजी पंचमृत दुःख ब्रह्मण भक्तिभूत मंत्र पुष्पाञ्जलि समर्पयामि। इति स्वराम चतुर्थय रुद्र पूजन। प्रेमगति संक्रस्य पार्वती प्रजापति ऋषि गायत्री छंद रुद्र देवता स्वराम चतुर्थय रुद्र पूजने विनियोग। गोपुरवस्व त्र्यंबकं जामहे सुगन्धि पुत्रवर्धनो वरदारु कन्यमन्धामृतरुघामृतात् भगवतो गुरुभुजाभ्याम् अग्नाय परमान्यास ध्यान भोग्यालेपन भूषित सुलधनो शिरोदत्तामङ्गलो वामाङ्गे गिरिजा अनागटितके साधुरचरणा बरो नेत्राग्नि प्रदीप्तो तुदातिरः कालकरपा दिभूषं कल्याणमीशं गिरिना सकल गुणहर योगाधिरूढ भजे। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्युर्मुखीयमृतात् रुद्राय नमः। आवाहयामि। अत्रागच्छ, इह गच्छ, इह तिष्ठ, अत्राधिष्ठानं कुरु। मत्पूजा घृतिकम् आवाहनं संस्थापनं सन्निधानं सन्निधोधनं सकल जनापगुण्ठनं जन्मदिनामकुरुतेतु महामुद्रा प्रविकरामि। ओम रुद्राय नमः। रुद्राय सर्वोपचारार्थे आसनो नमः, पादासनो नमः, पाद्यं नमः, शिरसरघोषा गन्धो नमः, पुष्पाणि गोचर धूपदीपन्ते पद्मासनयोगं प्राणादि पञ्चमुद्रापदरस्य हस्ते पुष्पाञ्जलि गृहीत्वा भोग्यालेपन भूषित प्रविलस नेत्राग्निदीपाङ्कुर कण्ठे पन्नगपुष्पदाम सुभगो गङ्गाजलै पूरित ईशताम्रजटाग्रह पल्लव गुणयुक्तो न्यस्तोदगणमङ्गते शम्भो मङ्गल कुम्भतामुपगता भूयतमसदा श्रेयसो। ओम।